अथ दधिवामनस्तोत्रम्। हेमाद्रिशिखराकारं शुद्धस्फटिकसन्निभम् पूर्णचन्द्रनिभं देवं द्विभुजं वामनं स्मरेत्। पद्मासनस्थं देवेशं चन्द्रमण्डलमध्यगम् ज्वलत्कालानलप्रख्यं तटित्कोटिसमप्रभम् सूर्यकोटिप्रतीकाशं चन्द्रकोटिसुशीतलम् चन्द्रमण्डलमध्यस्थं विष्णुमव्ययमच्युतम् श्रीवत्सकौस्तुभोरस्कं दिव्यरत्नविभूषितम् पीताम्बरमुदाराङ्गं वनमालाविभूषितम् सुन्दरं पुण्डरीकाक्षं किरीटेन विराजितम् षोडशस्त्रीपरिवृतम् अप्सरोगणसेवितम् ऋग्यजुस्सामाथर्वाद्यैर्गीयमानं जनार्दनम् चतुर्मुखाद्यैर्देवेशैस्तोत्राराधनतत्परैः सनकाद्यैर्मुनिगणैस्तूयमानमहर्निशम् त्र्यम्बको महादेवो नृत्यते यस्य सन्निधौ। दधिमिश्रान्नकवलं रुक्मपात्रं च दक्षिणे करे तु चिन्तयेद्वामे पीयूषममलं सुधीः। साधकानां प्रयच्छन्तमन्नपानमनुत्तमम् ब्राह्मे मुहूर्ते चोत्थाय ध्यायेद्देवमधोक्षजम्। अतिसुविमलगात्रं रुक्मपात्रस्थमन्नं सुललितदधिखण्डं पाणिना दक्षिणेन कलशममृतपूर्णं वामहस्ते दधानं तरति सकलदुःखाद्वामनं भावयेद्यः। क्षीरमन्नमन्नदाता लभेदन्नाद एव च पुरस्तादन्नमाप्नोति पुनरावर्तिवर्जितम्। आयुरारोग्यमैश्वर्यं लभते चान्नसम्पदः। इदं स्तोत्रं पठेद्यस्तु प्रातः काले द्विजोत्तमः। अक्लेशादन्नसिद्ध्यर्थं ज्ञानसिद्ध्यर्थमेव च। अभ्रश्यामः शुभ्रयज्ञोपवीति सत्कौपीनः पीतकृष्णाजिनश्रीः छत्रीदण्डे पुण्डरीकायताक्षः पायाद्देवो वामनो ब्रह्मचारी। अजिनदण्डकमण्डलुमेखलारुचिरपावनवामनमूर्तये मितजगत्त्रितयाय जितारये निगमवाक्पटवे बटवे नमः। श्रीभूमिसहितं दिव्यं मुक्तामणिविभूषितम् नमामि वामनं विष्णुं भुक्तिमुक्तिफलप्रदम्। वामनो बुद्धिदाता च द्रव्यस्थो वामनस्मृतः। वामनस्तारकोभाभ्यां वामनाय नमो नमः। इति श्रीदधिवामनस्तोत्रम्।